नमः पार्वतीपतये हर हर महादेव। भाष्यं वामकरे निधाय परतश्चिन्मुद्रया बोधितं प्राक्पुण्डीवरदण्डशिष्यसहितं पद्मासनस्थं विभुं भावे भस्मधरं सुधाकरनिभं रुद्राक्षहारागले श्रीमच्छङ्करपूज्यपादमनिशं ध्यायाम्यहं सद्गुरुम्। भस्मोद्धूलितसर्वाङ्गं काञ्चनाभं यतीश्वरं दण्डं च ज्ञानमुद्रां च बाहुभ्यां दधतं क्रमात् षण्मतस्थापकं लोके कलौ शङ्करदेशिकं ध्यायेऽहं भगवत्पादम् अद्वैतज्ञानदायकम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। वागीशाद्यास्य मनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्यास्यस्तन्नमामि गजाननम्। यत्कारुण्यकणस्पर्शान् मूको वाचस्पतीयति ब्रह्मोपेन्द्रशिवैर्वन्द्यां नौमि तां वागधीश्वरीम्। यस्य निःश्वसितं वेदायो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। भूमिमुपस्पृशेत् ओम अग्नयेळानमेळानमऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो नमो अस्तु देवेभ्यः शिवानश्चन्दमा भव सुमृळीका सरस्वती माते व्योमसन्दृशि भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः स्तुष्टुवांसस्तनूभिर्व्यसेन देवैः दह्यदायुः शन्न इन्द्राग्निभवतमोभिः शन्न इन्द्रावरुणाराधया शमिन्द्रा सोमा सुविता यशंयोशन्न इंद्रा भूषणा वाजे साधु स्तुषे जनम सूरतन्नव्यसीभिर्गीर्भिर्मित्रा वरुणा सुम्नयन्ता त आगमन्तु ते श्रुवन्तु सुक्षत्रा सो वरुणो मित्रो अग्निः कया निश्चित्रा भूवदूती सदा वृधसखा कया शजिष्ठया वृता कस्त्वा सत्योमदा नामहिष्ठो मत्सदन्धसः दृढाची दारुजेवसु अभीषुणसखी नाम विदाचरिद्रूणां शतं भवास्युतिभिः स्यो न पृथिवी भवानृक्षरा निवेशनीयच्छा न शर्म सप्रथाः ओष्ठापिधानानकुलीरुद्रैः परिवृतापविः सर्वस्यैवाचि ईशाना चारुमामिह वादयेत्। ॐ उदितशुक्रियं दधेत् तमहमात्मनि दधे अनुमामैः इन्द्रियं मयि श्रीर्मयेशः सर्वस्य प्राणसबलः उत्तिष्ठाम्यनुमाश्रीः उत्तिष्ठत्वनुमायन्तु देवताः अदब्धं चक्षुरिषितं मनः सूर्यो ज्योतिषां श्रेष्ठो दीक्षेमामाहिंसीः तच्चक्षुर्देवहितं शुक्रमुच्चरत पश्येम शरदशतं जीवेम शरदशतं त्वमग्ने व्रतपासि देव आमर्त्येष्वा त्वं यज्ञेषु ईड्यः शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितमाविराविर्मेधि वेदस्य महाणीस्थश्रुतं मे मा प्रहासीर्नेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवत्ववतु मामवतु वक्तारमवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। सभायै नमः। पदसंज्ञाने अस्मिन् संस्कृतभारती भवने वेदमहोत्सवे चतुर्थदिने ऐत्रेयोपनिषत्
चिंतने वयं सर्वे उपस्थिताः उपविष्टाः सर्वेषां स्वागतम्। कर्मानुष्ठानानन्तरं ज्ञानार्हता सिद्धये मध्ये उपासनम् आवश्यकम्। उपासनं यत् श्रेष्ठमस्ति, यत् उत्तममस्ति तस्य ध्यानम् इति उपासनस्य सामान्यस्वरूपम्। किं श्रेष्ठं, कस्य उपासनं कर्तव्यं तद्विषये आरम्भः कृतः। कर्मानुष्ठानावसरे महाव्रते निष्कैवल्याख्यशस्त्रे उपासनाबुद्धिः कर्तव्या, नाम उक्तबुद्धिः कर्तव्या, श्रेष्ठबुद्धिः कर्तव्या। इतः आरभ्य शनैः शनैः स्थूलतः सूक्ष्म उपासनानि श्रुतिः अत्र बोधयति। सूक्ष्म उपासनेषु ब्रह्मांडे स्थूलस्य उपासनम् आदौ उक्त्वा तदनन्तरं पिंडे स्वशरीरे पुरुषशरीरे उपासनम् इति द्वितीयम् उक्त्वा ततः परं शरीरस्य उपासनं नास्ति, अपि तु शरीरे विद्यमानः यः प्राणः अस्ति सः उक्तवाचकः नाम श्रेष्ठः, तस्य उपासनं कर्तव्यं। तर्हि यः उपास्यः भवति तस्य स्वरूपं, तस्य गुणाः, तस्य लक्षणं, तस्य वैशिष्ट्यं, तस्य महत्त्वं ज्ञातव्यम्, अन्यथा उपासनं न सिद्ध्यति। अतः प्राणस्य कथं शरीरे प्रवेशः इतः आरभ्य शरीरे श्रेष्ठं किं तदपि निरूपितम्। तत्र चक्षुरादि इन्द्रियादिभिः अपि सेव्यः पूज्यः स्वामित्वेन अङ्गीकृतः प्राणः उपास्यः इति निर्णीतम्। तदर्थं श्रुतिवाक्यमपि प्रदर्शितं, त्वमस्माकं तवस्मसि। तदनन्तरं सः एव प्राणः यः शरीरे सन् श्रेष्ठः अस्ति, सः एव केवलं शरीरे श्रेष्ठः इति न, शरीरात् बहिः ब्रह्माण्डे अपि सः एव श्रेष्ठः इति दर्शयितुं तस्य केचन गुणाः प्रदर्शितवन्तः। तत्र प्रथमतया कालस्वरूपः अपि एषः एव। प्रातः सायम् इमौ शब्दौ कथं प्राणेन संगतौ प्राणेन सम्बद्धौ तदपि दर्शितम्। तदनन्तरं तस्यैव अन्ये अपि विशेषाः प्रतिपादिताः। यद्वयं सत्यभाषणम् इति वदामः, सत्यम् इति यत् तत्त्वं वदामः, चक्षुर्वै सत्यम् इति यद् वदामः, तत्रापि सः प्राणस्यैव उत्कर्षः इति दर्शितवन्तः। एतावान् विचारः, एतावान् ग्रन्थभागः ह्यस्तनचिन्तने अस्माभिः आलोचितः। तदनन्तरम् अग्रे अस्मिन्नेव अध्याये इतोपि केचन गुणाः तस्यैव प्राणस्य प्रतिपादयन्ति। तान् गुणान् क्रमशः पश्यामः। तत्र आदौ षष्ठे खण्डे एवमस्ति मूलम्। तस्य वाक्तन्तिर्नामानि दामानि तदस्येदं वाचा तन्त्या नामभिर्दामभिः सर्वं सितं सर्वं हिदं नामनि
सर्वं वाचाभिवदति वहन्त्यः वा एनं दन्ति सम्बद्धाय एवं वेद एषः कश्चन गुणः अत्र प्रतिपादितः। किञ्चित् अस्य भाष्यानुरोधेन वयं चिन्तनं कुर्मः। अत्र सायणाचार्याः एवं भाष्यं कुर्वन्ति, यथा बहुबलिवर्धस्वामिनः वणिजः तद्बन्धनार्था काचिद्रज्जुः शङ्कुद्वये बद्ध्वा प्रसारिता भवति, तस्यां रज्जौ प्रत्येकं बन्धनाय पृथक् पाशा भवन्ति, तथा तस्य प्राणस्य वाक्तन्तिः शब्दसामान्यं प्रसारितदीर्घरज्जुस्थानीयं देवदत्तयज्ञदत्तादिनामानि पृथक् पृथक् बन्धनहेतुदामस्थानीयानि इति भाष्यम्। मूलं नावगम्यते, भाष्यमपि नावगम्यते। अतः इतोपि किञ्चित् तत्रैव तैः उदाहरणं प्रदत्तं, तस्यैव अस्माकं सरलसंस्कृतभाषया वक्तुं प्रयत्नः। सायणाचार्याणामपि संस्कृता एव भाषा, किञ्च सा अस्माकं कृते सरला नास्ति इति सरलसंस्कृतं। विद्यारण्यस्वामिनः सायणाचार्यः एकः एव नामभेदः। पूर्वाश्रमे सायणः, उत्तराश्रमे विद्यारण्यः एवं। तत्र ऐतिह्यं बहुधा वदन्ति, किञ्च बहवः एवं मन्यन्ते, एकः एव। विद्यारण्यवर्यः अग्रजः इति वदन्ति किल? स्यात् तदेव, अहम् अधिकं न जानामि। बहुधा वदन्ति तदर्थमेव। बलिवर्धः नाम वृषभः, यस्य अनेके वृषभाः भवन्ति, नाम ये लाङ्गल वहने अथवा अनांसि ओढुं समर्थाः ते बलिवर्धाः। अनेके बलिवर्धाः यस्य भवन्ति, नाम वृषभाः, अनेके वृषभाः यस्य भवन्ति, सः वृषभाणां स्वामी सर्वान् वृषभान् बध्नाति। तदर्थं किं करोति? तर्हि एका स्थूला दीर्घा रज्जुः शङ्कुद्वयं स्थापयित्वा बध्नाति। पुनः तस्याः सकाशात् एकम् एकं पाशम् एकस्य वृषभस्य कंठे बध्नाति। एवं एकस्याम् एव रज्जौ सर्वे वृषभाः बद्धाः भवन्ति। सर्वेषां कृते अत्र एकः शङ्कुः भवति, अत्र एकः शङ्कुः भवति, शङ्कुद्वये रूपिता काचन रज्जुः, तत्र पाशाः एव। यथा तथैव प्राणः इति यः अस्ति, तस्य वाक्तन्तिः, वाणी इति या अस्ति, सा प्राणः इति स्वामी तस्य रज्जुः अस्ति, उभयत्र बद्धा भवति। अत्र वाक्पदेन शब्दसामान्यं, तत्र यथा श्वेतः वृषभः, रक्तः वृषभः, कृष्णः वृषभः, एवं अन्यान्य वृषभाः तेनैव रज्वा अन्येन पाशेन बद्धाः भवन्ति, तथा
एकस्याम् एव वाचि सर्वेपि शब्दाः बद्धाः भवन्ति। शब्दसामान्याय रज्जुः वाक् तत्र देवदत्तः, यज्ञदत्तः, रामनाथः, प्रसादः, प्रणवः एवं अनेके बद्धाः भवन्ति। वाचः इदं वैशिष्ट्यं वर्तते यदत्र असंख्यातानि पदानि सन्ति। अकारादिक्षकारान्त वर्णैः पृथक् पृथक् योजनेन असंख्याताः शब्दाः उत्पद्यन्ते। तस्मात् बलिवर्धस्य दृष्टान्तः यथावत् युज्यते इति न, इति सामान्यतया बोधार्थः। शब्दसामान्यम् इति एका रज्जुः, तत्र सर्वे शब्दाः लग्नाः भवन्ति। तथा सत्यस्य प्राणस्य सति अस्य प्राणस्य संबंधिन्या वाक्सामान्यरूपया दीर्घतन्त्या नामविशेषरूपैः दामभिश्च सर्वमिदं स्थावरजङ्गमरूपं जगत् सितं बद्धम् इति ध्यायते। स्थावरं जगत्, जङ्गमं जगत् सर्वमपि वाच्यं भवति, मेयं भवति। मेयं परिमाणयोग्यं, वाच्यं वाचा कथितुं योग्यं। पदार्थः अस्ति किञ्च तस्य वाच्यता नास्ति, एवं न शक्यते। यतोहि प्रत्येकः अपि पदार्थः केनचित् शब्देन गृहीतो भवति। येन शब्देन यः पदार्थः गृहीतो भवति सः शब्दः तस्य पदार्थस्य नाम इति व्यवहारः। असंख्यातानि नामानि तथा च रूपाणि। नाम्नः विशेषः कः? नाम रूपं गृह्णाति, रूपं बध्नाति। रूपम् इत्युक्तौ व्यक्तिः, नाम इत्युक्तं शब्दः। अहं प्रणव आगच्छ इति वदामि, तर्हि भवन्तो नागच्छतः, यतोहि भवतः नाम प्रणव इति नास्ति, भवतः नाम प्रणवः इति नास्ति, प्रणव इति अस्य नाम। प्रणव आगच्छ इति कथनेन सः आगच्छति, अन्ये नागच्छन्ति। नाम प्रणव इति पदं तेन सह संलग्नं जातं। नाम शरीरं नाम रूपं, प्रणव इति नाम रूपनाम्नोः परस्परं समवायः। न्यायशास्त्रीय भाषायां समवायः। संज्ञा संज्ञी इति उच्यते। हाँ उच्यते, तथापि वक्तुं शक्यते, बहुधा वक्तुं शक्यते। शास्त्रपरिभाषानुसारेण यस्मिन् शास्त्रे यादृशी परिभाषा स्वीक्रियते तदनुसारं व्यवहारः भवति। सत्यं सत्यं। सर्वं जगत् अभिधेयरूपम् अभिधायके नामनि व्यवस्थितमिति लोकप्रसिद्धम्। अतः एव सर्वं वस्तु उद्दिश्य सर्वोऽपि पुरुषः वाचा तत्तन्नाम्ना अभिवदति। यदि येन नाम्ना पुरुषम् आकारयति सः एव पुरुषः रज्जुबन्धनेन आकृष्ट इव समागच्छति। तर्हि वाचः प्रभावः यः अस्ति, अत्र तात्पर्यं किं? प्राणो
उपासनायां प्राणस्य गुणत्वेन अत्र प्रतिपादयति। नाम यः वाग्व्यवहारः यद्वाचः सामर्थ्यं तत्सर्वमपि प्राणस्यैव उत्कर्षः गुणोत्कर्षः इति ज्ञेयं। यतोहि प्राणं विना वाक् न प्रवर्तते। प्राणं विना वागस्ति नास्ति। अतः यः वाग्व्यवहारः सर्वं जगत् सञ्चालयति तस्य वाग्व्यवहारस्यापि प्राणः एव आधारः। एषः एकः प्राणस्य गुणः एवं निरूपितम्। एवं प्रकारेण प्राणस्य गुणमिमं जानाति सः गौरवं लभते। बलिवर्दा इव वागाख्यतन्ति सम्बद्धाः सर्वे प्राणिनः एनम् उपासकं प्रतिवहन्ति पूजाद्रव्यमानयन्ति। अतः एव यस्य मुखे उत्तमा वाक् भवति, मधुरा वाक् भवति, सः लोकमान्यः भवति, लोकपूज्यः भवति। एवं प्राणस्य एकं गुणम् उक्त्वा अग्रे इतोपि अन्यं गुणं वदन्ति प्राणस्य। तत्र एवमस्ति मूलं तस्योष्णिग्लोमानि त्वग्गायत्री तृष्टुं मांसमनुष्टुप्स्नावान्यस्थि जगति पङ्क्तिर्मज्जा प्राणो बृहति सच्छन्दो विच्छन्नो यच्छन्दो विच्छन्दस्तस्मात् छन्दांसि इत्याचक्षते। छादेन्द्रिय हवा एनं छन्दांसि यस्याङ्गस्याञ्चिद्दिशि कर्मणः य एवमेतत् छन्दसां छन्दस्त्वं वेद। एवं प्रकारेण मूलम् उपनिषद्वाक्यम्। अत्रापि प्राणस्यैव अन्यं गुणं प्रतिपादयन्ति। यथा शरीरे सप्तधातवः तद्वत् प्राणस्य गायत्र्युष्णिकनुष्टुप् पङ्क्तितृष्टुप् जगति इति यानि सप्तछन्दांसि सन्ति तानि प्राणस्य धातवः। तर्हि किं छन्दः को धातुः? तदत्र प्रतिपादयन्ति। उष्णिक्लोमानि छन्दस्सु द्वितीयं छन्दः उष्णिकिति। यत्र 28 संख्याकानि अक्षराणि भवन्ति, अष्टाक्षरस्य द्वौ पादौ 12 अक्षरः एकः पादः। गायत्री उष्णिके अनुष्टुप् बृहति पङ्क्ति त्रिष्टुप् जगति इति सप्त। प्रधानानि छन्दांसि सप्त। अन्यानि यानि छन्दांसि सन्ति लौकिकानि वा भवन्तु वैदिकानि वा भवन्तु सर्वेषाम् आधारः इमानि सप्त छन्दांसि एव। तत्र अष्टाक्षरौ द्वौ पादौ 16 अक्षराणि भवन्ति। 12 अक्षरः तृतीयः पादः। एवं 28 संख्याकानि अक्षराणि भवन्ति। तत् उष्णिक् छन्दः। उष्णिक् छन्दसः स्वरूपम् एकं मन्त्रम् उक्त्वा कथयितुं शक्यते। ततश्च तस्य गुणः अपि वेदानुसारेण वक्तुं शक्यते। भुरादिसत्त्वव्याहृतीनां यत्र छन्दः सत्यं सप्तव्याहृतीनां सप्तानां व्याहृतीनां गायत्र्युष्णिकनुष्टुप् पङ्क्तितृष्टुप् जगत्यच्छन्दांसि इति उच्यते। सत्यं तत्र दैवी छन्दसां गतिः सा। तत्र तु तेषां लक्षणानि प्रसिद्धानि सन्ति।
सामान्यतः नवग्रहमन्त्रान् सर्वे जानन्ति। नवग्रहमन्त्रेषु शनैश्चरमन्त्रः शमग्निरग्निभिः करच्छन्नस्तपतु सूर्यः शं वातो वात्वरपापसृधः इति शनैश्चरमन्त्रः इति वदन्ति। सः मन्त्रः औष्णिकछन्दसि अस्ति। शमग्निरग्निभिः करत् 8 अक्षराणि, शन्नस्तपतु सूर्यः 8 अक्षराणि, शं वातो वात्वरपा अपसृधः 12 अक्षराणि। एवम् अत्र 28 संख्याकानि अक्षराणि। उष्णिक्छन्दसः प्रभावं वा फलं वा वेदे अन्यत्र एवं प्रतिपादितमस्ति। उष्णिः वायुष्कामः कुर्वेत आयुर्वा उष्णिक सर्वमायुरेति एवं विद्वान् उष्ण्यहो कुरुते। यः आयुष्कामः आयुषः अभिवृद्धये उष्णिक्छन्दः आश्रयणीयं भवति। उष्णिक्छन्दसः आश्रयणेन आयुष्याभिवृद्धिः भवति। यहाँ अस्माभिः दीक्षणीयष्टिविषये विचारः कृतः। ऋतं वाव दीक्षा सत्यं दीक्षा। तत्रैव दीक्षणीयेष्टौ प्रधानहोमानन्तरं कस्मिंश्चिदपि कस्याञ्चिदपि इष्टौ होमे यज्ञे पूर्वाङ्गं भवति, प्रधानहोमः भवति, अन्ते उत्तराङ्गम् इति वदामः। प्रधानहोमोत्तरं स्विष्टकृतहोमः इति अत्यन्तम् आवश्यकः भवति। श्रौते कर्मणि अपि अस्ति, स्मार्ते कर्मणि अपि भवति। यदि कर्मकाण्डे प्रविशामः तर्हि तत्र बहु विचारः शक्यते। यः हविः अस्माभिः स्वीकृतः देवतायै कृते हविः निर्मितो भवति। चरुः वा पुरोडाशो वा तत्र निर्माणावसरे आदौ धान्यग्रहणं क्रियते। इंद्राय त्वा जुष्टं निर्वपामि, चतुरश्चतुरो मुष्टिं निर्वपति। इंद्राय त्वा जुष्टं निर्वपामि, अग्नये त्वा जुष्टं निर्वपामि, विष्णवे त्वा जुष्टं निर्वपामि, रुद्राय त्वा जुष्टं निर्वपामि। चतस्रः मुष्टिः धान्यम् एकाहुति होमार्थं। तदनन्तरं तस्य धान्यस्य प्रोक्षणं, तदनन्तरं तस्य खण्डनं, पेषणं, तुषा पृथक्करणं, तदनन्तरं तस्य श्रवणं, चरुश्रवणं वा भवतु, पुरोडाशश्रवणं वा भवतु। श्रवणानन्तरं पुनः तत्र संस्कारः अभिघारादिकं भवति। संस्कारानन्तरं गोत्रधर्मानुसारेण हविर्ग्रहणं। पुरोडाशः अस्ति, येषां 3 प्रवराः, नाम त्रिप्रवराः इति वदामः। तेषां कृते श्रुवेण उपस्थीर्य आदौ ध्रुवायां यत् आज्यं भवति तत् श्रुवेण श्रुच्याम् एकवारं सकृद्गृहीत्वा पुरोडाशस्य मध्यात् एकं भागं, पूर्वार्धात् अपरं भागम्, एवं भागद्वयं स्वीकर्तव्यं। भागः अपि कियान् भागः भवेत्, कथं स्वीकर्तव्यः, तत्रापि कर्मकाण्डे मीमांसायां विचारः अस्ति। अंगुष्ठपर्वमात्रं स्वीकर्तव्यम्, एवं निष्कास्य स्वीकर्तव्यं पुरोडाशः। द्विवारं स्वीकृतं, पुनः उपरिष्टात् अभिघारः, पुनः अत्रापि अभिघारः। एवं प्रकारेण गृहीत्वा होमः क्रियते, स्वाहा अथवा ऊषिडिः।
प्रधानहोमोत्तरं स्विष्टकृतहोमावसरे मध्यात् पूर्वार्धात् न गृह्यते, द्विवारमपि न गृह्यते, अपितु उत्तरार्धात् सविष्टकृतम्। स्विष्टकृत आहुत्यर्थम् उत्तरार्धात् सकृदेव गृह्यते, द्विवारं न गृह्यते। यदि पञ्चावत्ति नाम पञ्चप्रवरः यदि यजमानः, तर्हि मध्यात् एकः भागः, पूर्वार्धात् एकः भागः, पश्चार्धात् एकः भागः एवं स्वीकर्तव्यं भवति। मध्यात् पूर्वार्धात् पश्चार्धात् इति पञ्चावत्तीनाम्, अनन्तरम् उत्तरार्धात् स्विष्टकृतं। तत्र स्विष्टकृतहोमावसरे वदन्ति कामनानुसारेण, यद्यपि स्विष्टकृतहोमार्थं देवता अग्निः, स्विष्टकृतहोमस्य देवता अग्निः, यतोहि वयं विष्णुयागं कुर्मः, विष्णवे स्वाहा विष्णवे स्वाहा विष्णवे स्वाहा दद्मः, किञ्च विष्णुं प्रति कः प्रापयति? अग्निः। भवतः सम्मुखे प्रत्यक्षः देवः कः? अग्निः। तर्हि अग्नौ किं दत्तम्? अतः स्विष्टकृतहोमः। तत्र प्रभूतं दीयते, देवतये यावान् भागः दीयते ततोपि अधिकः भागः अग्नये दीयते, स्विष्टकृतसंज्ञकाय अग्नये। तत्र अग्निमन्त्राः सर्वेषु छन्दस्सु सन्ति। तर्हि कः मन्त्रः स्वीकर्तव्यः स्विष्टकृतहोमार्थम् अग्नौ आहुत्यर्थं? तत्र एषः विचारः। गायत्र्यो स्विष्टकृतसंयाज्ये कुर्वीत तेजस्कामो ब्रह्मवर्चसकामः। यदि यजमानः तेजस्कामः अस्ति, ब्रह्मवर्चसकामः अस्ति, तर्हि सः गायत्री अग्निमन्त्रेण नाम गायत्री छन्दसि अग्निमन्त्रेण स्विष्टकृतहोमं कुर्यात्। एवं यदि यजमानः आयुष्कामः, तर्हि उष्णिक् छन्दसि विद्यमान अग्निमन्त्रेण होमं कुर्यात्। यदि यजमानः स्वर्गकामः, तर्हि अनुष्टुप् छन्दसि विद्यमानेन मन्त्रेण। केवलं छन्दोभेदः, छन्दोभेदेन कामनाभेदः। देवता सा एव, अग्निः एव देवता, होमः अपि सः एव, स्विष्टकृतहोमः एव, द्रव्यं तदेव। देवता भेदः नास्ति, द्रव्यभेदः नास्ति, केवलं कामनाभेदेन छन्दोभेदः एवं। नाम छन्दसां वैशिष्ट्यम् इति वदन्नस्मि। अनुष्टुभौ स्वर्गकामः कुर्वीत, बृहत्यौ श्रीकामो यशस्कामः वा। यः श्रीकामः भवति, यशस्कामः भवति, सः बृहती छन्दसि विद्यमानेन अग्निमन्त्रेण स्विष्टकृतहोमं कुर्यात्। पङ्क्तियज्ञकामः कुर्वीत, पान्तो वै यज्ञः। यदि यज्ञाः मे सन्तु इति यज्ञकामः यजमानः, तर्हि पङ्क्तिछन्दसि विद्यमानेन अग्निमन्त्रेण स्विष्टकृतहोमं कुर्यात्। एवं त्रिष्टुः वीर्यकामः कुर्वीत, वीर्यकामः यजमानस्य त्रिष्टुप् छन्दसि विद्यमानेन मन्त्रेण जगत्यौ पशुकामः कुर्वीत। विराजौ अन्नाद्यकामः कुर्वीत। विराट् इति अन्यत् छन्दः। अत्र स्विष्टकृतहोमे अस्मिन् प्रकरणे दीक्षणीयेष्टौ यद्यपि एवं सर्वं कर्तुं शक्यते, तथापि अन्ते वेदः एवम् आदिशति, तस्मात् विराजावेव कर्तव्ये। तत्र विराट् छन्दसि विद्यमानेन मन्त्रेण एव स्विष्टकृतहोमः कर्तव्यः। यतोहि विराट् छन्दसः फलमस्ति अन्नाद्यकामः। यः अन्नसमृद्धः भवति, सः विश्वेषु राजति, स्वेषु राजति। सर्वं फलं
तत्र यथा सर्वं पदं हस्तिपदे निमग्नमिति वेदान्तशास्त्रे वदन्ति तद्वत् यः अन्नसमृद्धः तस्य अन्यानि फलानि स्वयमेव भवन्ति। तेजः वा ब्रह्मवर्चसं वा आयुर्वा स्वर्गो वा सर्वमपि सम्भवति, आदौ अन्नसमृद्धिः आवश्यकी। तस्मात् विराट् छन्दसि मन्त्रेण कर्तव्यमिति प्रेद्धो अग्ने दीदिः पुरोनोजस्त्रया सूर्म्या अयविष्ठा त्वां शश्वन्त उपयन्ति वाजाः। इयं विराट्। प्रेद्धो अग्ने इमो अग्ने इति इमो अग्ने वीततमानि हव्याजसुरोवक्षि देवतानि प्रतिन ईं सुरभीणि युयन्तु। तत्र प्रेद्धो अग्ने इति पुरोणवाक्य, इमो अग्ने इति याज्य। श्रोतप्रक्रियां जानाति खलु भवान्? चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां समे विष्णुः प्रसीदतु। श्रुतं वा? एषः श्लोकः श्रुतो वा? महाभारते अस्ति एषः श्लोकः। अहं मन्ये शान्तिपर्वणि एव आगच्छति, शान्तिपर्वणि अथवा अनुशासनिके पर्वणि। तत्र भीष्मस्तवराजः इति। भीष्मः यदा अन्ते सर्वान् उपदेशान् कृत्वा उत्तरायणप्रवेशानन्तरं यदा तनुत्यागकामः तदानीं भगवन्तं स्तौति। तस्य स्तोत्रस्य नाम भीष्मस्तवराजः इति। तत्र एषः श्लोकः प्रायः श्राद्धकर्मणि पठन्ति इमं श्लोकम्। चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां समे विष्णु प्रसीदतु। तत्सत् ब्रह्मार्पणमस्तु। श्राद्धभोजनसमये यदा अन्नसमर्पणं क्रियते तदानीम् एषः श्लोकः पठ्यते। तस्मात् प्रायः सर्वे शृण्वन्ति। कथं वैशिष्ट्यमस्ति भवतु नाम महाभारते कूटश्लोकाः इति वदामः खलु। अत्रैव पश्यतु, श्लोकस्य सामान्यः अर्थः कः? किमपि अवगच्छति वा? चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां। किम् अवगम्यते? किमपि न अवगम्यते। चतुर्भिः किं, द्वाभ्यां किं, पञ्चभिः किं, पुनः द्वाभ्यां किं, किमपि न अवगम्यते। यदा इष्टिप्रकरणं अक्षराणि तर्हि एतत् सर्वं यज्ञप्रक्रिया सम्बद्धं भवति। यः श्रौतयज्ञं जानाति, श्रौतयज्ञे प्रधानहोमावसरे काचन प्रक्रिया भवति। नाम सा देवसंसदेव। तस्मादेव वेदे वदन्ति इयं वेदिः परो अन्तः पृथिव्याः। प्रश्नः कृतः, पृच्छामि त्वा परमन्तं पृथिव्याः। पृथिव्याः परः अन्तः कः? समुद्रः पृथिव्याः अन्तः इति सामान्यतया वयं पश्यामः। जलाशयः पृथिव्याः अन्तः एवं वदामः। किञ्च वेदः वदति पृथिव्याः अन्तः समुद्रः न, इयं वेदिः। यत्र देवताः हूयन्ते सा यज्ञवेदिः एव पृथिव्याः अन्तः। नाम पश्चिमे गार्हपत्यायतनं भवति, प्राक् आहवनीयायतनं भवति, दक्षिणस्याम् अन्वाहार्यपचनायतनं भवति। त्रयाणाम् आयतनानां मध्ये संयोजकः यः भूभागः वेदिः इति पदवाच्यः। चतुर्भुजेन निर्मितं तत्र सत्यं तत्र वेद्याः बहूनि रूपाणि सन्ति। तत्र इष्टिवेदिः अन्या, चातुर्मास्यवेदिः अन्या, वाजपेयवेदी अन्या, अग्निष्टोमवेदी अन्या, तत्र गरुडचयनमिति वदामः, अग्निहोत्रवेदी अन्या एवं। तत्र गरुडचयनमित्युक्तौ सापि वेदिः।
किञ्च तत्र पूर्ववेदिः उत्तरवेदिः एवं भवति। पूर्ववेदिः अन्या उत्तरवेदिः अन्या। उत्तरवेदिः अग्निष्टोमादिषु भवति। तर्हि इयं वेदिः अन्तः पृथिव्याः परः अन्तः, यतोहि एषः साक्षात् देवलोकः इति भावः। यज्ञभूमिः इत्युक्तौ देवलोकः, यथा पदम् इत्युक्तौ संस्कृतलोकः। अमेरिकादेशे अस्ति स्वार्थपराणां काम अर्थकामसक्तानां वेदविमुखानाम् अत्र बाहुल्यं, तथापि पदं तथा न, यतोहि एषः संस्कृतलोकः, संस्कृतभूमिः, संस्कृतभवनम्। अत्र अर्थः अर्थचिन्तनम् अर्थप्राधान्यं नास्ति, अत्र कामः कामसेवनं कामप्राधान्यं नास्ति, अत्र किं प्रधानं संस्कृतमेव। निगमभाषा सर्वदा श्रूयमाणा। निगमभाषा जयतु जयतु माता भारती भारतञ्च। तद् इयं वेदिः पर्वन्तः पृथिव्याः। तर्हि तत्र वेद्याः परितः, यथा वेद्याः दक्षिणभागे यजमानः, तस्य पार्श्वे तस्य पत्नी उपविशति, यजमानस्य पूर्वभागे ब्रह्मा उपविशति, गार्हपत्यायतनस्य समीपे होत्रसदनम्, आहवनीयस्य उत्तरे आग्नेयस्य आसनं भवति, आहवनीयस्य पश्चात् वेद्याः बहिः अध्वर्योः स्थानं भवति। वेद्यां भागद्वयं कल्पयित्वा वेद्याः पुरोभागे पात्रासाधनं क्रियते, वेद्याः पश्चात् भागे हवींषि स्थाप्यन्ते, नाम हविर्द्रव्याणि। हविर्द्रव्याणां स्थापनं पश्चात् भागे भवति, पुरोभागे पात्राणि स्थाप्यन्ते, एवं स्वरूपमस्ति। तदानीं प्रधानहोमस्य प्रक्रिया कथं जायते? तर्हि चतुर्भिश्च आदौ अध्वर्युः प्रेषं ददाति, आश्रावय, चत्वारि अक्षराणि, चतुर्भिश्च। तत्र अध्वर्योः वाक्यं श्रुत्वा आग्नेयः अस्तु श्रौषट् इति वदति, प्रतिप्रेषः चतुर्भिश्च। तदनन्तरं पुनः अध्वर्युः यज द्वाभ्यां। तदानीं होता पुरोणवाक्यां पठति, अग्निर्मूर्धा भुवः अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपां रेतां सिजिन्वतो, एवं पुरोणवाक्यं पठति। पुरोणवाक्यपठनसमये अध्वर्युः पुरोडाशं गृह्णाति, यथा पूर्वमुक्तं पश्चात् मध्यात् पूर्वार्धात् इति पुरोडाशं गृह्णाति। तदनन्तरम् अध्वर्युः अग्नेः दक्षिणतः, नाम आहवनीयायतनस्य दक्षिणतः उदन्मुखः स्थित्वा यदा होता याज्ञां पठति, याज्ञान्ते वौषट् इति श्रवणसमये जुहोति। तत्र यदा अध्वर्युः तत्र गच्छति हविर्ग्रहणं कृत्वा, तदानीं होता याज्ञां पठति। तत्र याज्ञापठनसमये ये यजामहे इति आरम्भः, ये यजामहे इति उक्त्वा देवतापदं
अग्निं विष्णुं रुद्रं या देवता भवति सा इंद्राग्नि ये यजामहे अग्निम् इति उक्त्वा अग्नेः याज्ञामन्त्रं पठति। भुवो यज्ञस्य रजसश्च नेता यत्रानिर्भिः सजसे शिवाभिः दिवि मूर्धानन्ददिशे स्वर्षान् जिह्वाम् अग्ने च कृषे हव्यवाहाम् वौषट् वौषट् इति यदा सः शृणोति तदा होमं करोति। वौषट् इति पुनः अक्षरद्वयं चतुर्भिश्च चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां समे विष्णुः प्रसीदतु तादृशः यज्ञपुरुषः परमात्मा मे प्रसीदतु इति। वयं विष्णुसहस्रनामस्तोत्रं पठामः। विश्वं विष्णुर्वषट्कारः। वषट्कारः नाम किं केपि न जानन्ति। विश्वस्मै नमः विष्णवे विष्णवे नमः वषट्काराय नमः। किञ्च वषट्कारो नाम किं? यज्ञे यज्ञसमये यस्य श्रवणेन होमः क्रियते सः वषट्कारः। एवं व्यवस्था अस्ति। अस्तु तर्हि इदानीं वयं छन्दसां विचारे स्मः। अत्र उष्णिक् छन्दसः यतो हि तस्य उष्णिक् लोमानि तर्हि उष्णिक् छन्दः तस्य प्राणशरीरस्य प्राणात्मकस्य देहस्य लोमस्थानीयः स्थानीयम्। उष्णिक् छन्दः इत्युक्तौ प्राणस्य लोमानि लोमानाम् अधः भवति त्वक्। तर्हि त्वक् स्थानीयं छन्दः किं? त्वक् गायत्री गायत्री छन्दः त्वक् स्थानीयः। त्वचः अन्तः किं भवति? मांसं। त्वक् नाम चर्म। एकमेव त्वगेव चर्म चर्म एव त्वक्। तस्य अन्तः पदार्थः मांसं मांसं। त्रिष्टुप् छन्दः मांसस्थानीयः स्थानीयः। तदनन्तरं स्नावा स्नायु। अनुष्टुप् छन्दः स्नायुस्थानीयः स्थानीयः। ततः अन्तः भवति अस्थि। अस्थि जगति जगति छन्दः अस्थिस्थानीयं भवति। पङ्क्तिच्छन्दः मज्जास्थानीयो भवति। मज्जा नाम ज्ञानतन्तु अथवा संधानं संधायका मांसविशेषः। अस्थिसंधायकाः मांसखण्डाः। यस्य अन्तः नाड्यः भवन्ति यतः रक्तप्रसरणं भवति यत्र बलं भवति यत्र च अन्तिमः धातुः शुक्रः अपि निहितो भवति यतः संज्ञानं लभते मनुष्यः। पादे यदि कण्टकः लग्नः भवति तर्हि क्षणात् मनुष्यः उपविशति नेत्रयोः जलम् आगच्छति मुखात् शब्दः आगच्छति हस्तौ तत्र गच्छतः। पादपीडा नेत्रयोः कथमनुभूता मुखेन कथमनुभूता हस्तेन कथमनुभूता तत्सर्वं यत् संज्ञानकार्यं चित्कार्यं तत् नर्व इति कथ्यते। ज्ञानतन्तु ते ज्ञानतन्तवः मज्जा मध्ये भवन्ति इति। अस्तु बृहती छन्दः प्राणस्थानीयः। बृहती छन्दः प्राणस्थानीयः। एते सर्वे अन्यानि छन्दांसि इतः पूर्वोक्तं तथा अवयवस्थानीयानि। स छन्दोभिश्छन्नः तर्हि सः प्राणः बृहतीरूपः प्राणः अन्यैः छन्दोभिः छन्नः। छन्नः नाम
पिहितः पिहितः। स्पष्टतया न दृश्यते। यच्छन्दोभिश्छन्नः तस्मात् छन्दांसि इति आचक्षते। यतो हि एतैः छन्नः भवति प्राणः बृहत्याम्, अतः एतेषां नामानि छन्दः इति जातं। छन्दांसि, छन्दः इति शब्दस्य व्युत्पत्तिः। छन्दः नाम किं? तर्हि एतैः छन्नः भवति प्राणः बृहत्यां, बृहति स्वरूपः प्राणः, सः गायत्र्यादि छन्दोभिः छन्नः भवति, नाम पिहितः भवति, आच्छादितः भवति। यथा ईशावास्ये हिरण्मयेन पात्रेण सत्यस्यापिहितं मुखं, पंचछंद आहत्य सत्य सप्त सप्त नामरूपाणि गायत्री, उष्णे, अनुष्टु, बृहति, पंक्ति, सृष्टु, जगति। तत्र 24 अक्षरा गायत्री जानाति खलु? गायत्र्याः अक्षराणि 24, त्रयः पादाः। गायत्री स्वरूपं किं? त्रयः पादाः, एकैकस्य पादस्य अष्टौ अक्षराणि। उदाहरणम् आपोहिष्ठामयो भुवः, तान ऊर्जे दधातन, महेरणाय चक्षसे। मन्त्रः गायत्री मन्त्रः, गायत्री छन्दः। अत्र कति अक्षराणि सन्ति? गणयतु, 40 संख्याकानि अक्षराणि। तत्र त्रयः पादाः। आपोहिष्ठामयो भुवः प्रथमः पादः, तत्र 8 अक्षराणि। गणयतु गणयतु। अष्टैव। हाँ। तान ऊर्जे दधातन 8, महेरणाय चक्षसे 8, 8 8 8, त्रिगुणितम् 8 8 24। तदनन्तरं योगशोधमो सः अन्यः मन्त्रः, सः अन्यः मन्त्रः, सः अन्यः। तत्र आपोहिष्ठेति त्रिचेन, त्रिजस्याम्बरीष सिन्धुद्वीपापो गायत्री मार्जने विनियोगः त्रिजस्य। आपोहिष्ठामयोगोस्तानूर्जे दधातन महेरणाय चक्षसे प्रथमार्ग। योगशिवतमोरसस्तस्य भाजयते हनः मातरः द्वितीयार्ग। तस्मा अरंगमामवो यस्य क्षयाय जिन्वथा आपोजन यथा जनः तृतीयार्ग। तिसरा अपि गायत्र्यः एव। अत्र तिसरः गायत्र्यः एव। तथा उष्णिक् छन्दसि 28 संख्याकानि अक्षराणि। तर्हि 28 अक्षराणि कथं? पादः 8 खलु। तर्हि उष्णिक् छन्दसि विशेषः, तदेव पूर्वं कथितं। 2 पादौ 8 तृतीयः पादः 12 संवातो वातरपापसृतः 12 एवं। ततः परम् अनुष्टुप् छन्दः। तर्हि अनुष्टुप् छन्दसि 4 पादाः, तत्र पादसंख्या वर्तते, पादानाम् अक्षरसंख्या तु समाना। अनुष्टुप् उदाहरणं संध्यावन्दनं सर्वे कुर्वन्ति इति संध्यावन्दने एव वदामः। इदानीं वेदविचारः खलु। तद्ब्राह्मणोऽकारिषं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयुगुंषितारिषत् अनुष्टुप्। दधिक्रावणो वामदेवो दधिक्रावानुष्टुप् मार्जने विनियोगः अनुष्टुप् उदाहरणं। भवान् किम् उक्तवान्? भगवद्गीता श्लोकः। रामायणं सर्वं, महाभारतं सर्वं, भागवतं सर्वं सर्वम् अनुष्टुप्। यतो हि सर्वे स्वर्गम् इच्छन्ति इति कारणेन छन्द नाम लौकिके छन्दसि आद्यं छन्दः अनुष्टुप्, वैदिके छन्दसि आद्यं छन्दः गायत्री। गायत्री उष्णिक्, एते द्वे लौकिके न स्तः, लौकिकवाङ्मये न स्तः, केवलं वेदवाङ्मये एव। अन्यत् पञ्चलौकिकव्यवहारः अस्ति वा? न, गायत्री उष्णिक् अन्तरेण अन्यानि सन्ति, पञ्च कवयः रचयन्ति। किञ्च लौकिके तेषां नामानि भिन्नानि भवन्ति, स्वरूपं भिन्नं भवति।
पादसङ्ख्या भिन्ना भवति। एवं तस्मादेव छन्दश्शास्त्रे पिङ्गलः अथ लौकिकम् इति अध्यायान्तरं वदति। आदौ वैदिकं छन्दः उक्त्वा प्रथमे अध्याये अथ लौकिकम् आत्रैष्टुभाच्च यदार्हम् पिङ्गलस्य छन्दश्शास्त्रे, परन्तु वेदाङ्गे वेदाङ्गस्य एव विषयः वदन्नस्मि। केवलं वेदाङ्गे छन्दशास्त्रे केवलं सप्त नहीं अहं वेदाङ्गमेव वदन्नस्मि। पिङ्गलाचार्यस्य एव वदन्नस्मि। पुस्तकमपि दर्शयामि। मयरसतज भनलगसंहितं जगदीयस्य वेदाङ्गे लौकिक अस्ति अध्याय द्वितीयाध्याये। सर्वमपि छन्दशास्त्रं पिङ्गलेन सुष्ठुतया निबद्धमस्ति। अस्तु, अनुष्टुप् छन्दसि 32 संख्याकानि अक्षराणि 4 पादाः। ततः परं बृहती छन्दः, तत्र पुनः पादाः 4 एव, किञ्च अक्षराणि 36 संख्याकानि। तर्हि कथं सम्पद्यते? तर्हि तत्र किं कुर्वन्ति? 3 पादाः 8 अक्षराः, 4थः पादः 12 अक्षरः। बृहती उदाहरणं लौकिके प्रसिद्धं सर्वेषां परिचितः बृहती छन्दसि मन्त्रः। सन्ध्यावन्दने नास्ति। हाँ, तदेव स्मरन्नस्मि। सन्ध्यावन्दने न स्मरामि बृहती। मित्रस्य शिक्षणे धृतः तदा मित्रस्य चर्षणे धृतो वो देवस्य सानसि गायत्री एव। द्युम्नं चित्रश्रवस्तमं गायत्री एव। माचिदन्यद्विशंसत सखायो मारिषण्यता इन्द्रमित्स्तोता वृषणो सचासुते मुहुरुक्था च शंसता बृहति। संध्यावन्दने नास्ति। रुद्राध्याये सन्ति। अहं मन्ये असौयस्ताम्रो अरुणोत बभ्रुषु मङ्गलः ये चेमागो रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वै शाग्मुषेडीमहे। न पंक्तिः भवेत्। तत्र कोऽपि मन्त्रः अस्ति बृहती छन्दसि। नमस्ते रुद्रमन्यवे अनुवाक्ये अस्ति। गणना कर्तव्या। यजुर्वेदे तथा चिन्तनं न कुर्वन्ति, अभ्यासं न कुर्वन्ति। ऋग्वेदे तु सा स्थितिः अस्ति। अतः वयं सुलभतया वदामः। अस्तु, तदनन्तरं पङ्क्तिछन्दः। पङ्क्तिछन्दसि 40 संख्याकानि अक्षराणि, पंचपदा पंक्तिः। हाँ, पंचपदा पंक्तिः। पंक्तेः लक्षणमेव पंचपदा पंक्तिः। पादानां अक्षरसंख्या 8 एव। 8 अक्षराणां पञ्चपादाः मिलित्वा पंक्तिः भवति। चंद्रमा अप्स्वा अंतरासु पर्णो धावते दिवि नवो हिरण्यनेमयः पदं विन्दन्ति विद्युतो वित्तम्यस्य रोदसी पंक्ति। उदाहरणं। तदनन्तरं त्रिष्टुप्। त्रिष्टुप् मध्ये 44 संख्याकानि अक्षराणि, 4 पादाः, पादस्य 11 अक्षराणि। वेदे यः यत् त्रिष्टुप् छन्दः तदेव साहित्ये इन्द्रवज्रा, उपेन्द्रवज्रा इति। अथ प्रजानामधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां यशोधनो धेनुवृषेर् वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुवृषेर्मुमोच गणयतु। 44 अक्षराणि। न जायते म्रियते वा कदाचित् न जायते म्रियते वा कदाचित् इत्यादि श्लोकः। वदतु वदतु। न जायते न म्रियते। हाँ, सोऽपि सत्यं। न जायते म्रियते वा कदाचिन्नायं भूत्वा भवितावान् भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यवर्णमादिप्रियम्
वर्णं तमसः प्रस्तात् कति पादः चत्वारः चत्वारि पादः चत्वारः एव एकादश हा एकादश अक्षराणि एकादश तत्र गुरुलघु व्यवस्था गणव्यवस्था तत्र गणव्यवस्था भवति वेदे गणव्यवस्था नास्ति गणव्यवस्था वेदे स्वरव्यवस्था अस्ति अत्र स्वरव्यवस्था नास्ति वेदे स्वरव्यवस्था अस्ति अत्र गणव्यवस्था अस्ति ओ तत्र तन्न ज्ञातम् स्वरव्यवस्था अत्र कुत्र अस्ति वेदे गणव्यवस्था नास्ति स्वरव्यवस्था एते माया रासा ताजा भान एते ये गणाः सा व्यवस्था वेदे साक्षात् नास्ति लौकिके सो अक्षराणि स्वरः इत्युक्ते स्वराः व्यवस्थाम् अनुसृत्य एव आगच्छन्ति वेदे सर्वत्र तथा वा तथा नास्ति स्वराणाम् आधारः पदप्रकृतिः यास्कः निरूप्य वदति पदप्रकृतिसंहिता पदप्रकृतीनि सर्वचरणानां पार्षदानि अत्र बहुत्र उदाहरणं वदामि नमस्ते रुद्रमन्यव उतो देशवे नमः वाक्यं जानाति खलु आमां अत्र स्वराः सन्ति नमस्ते रुद्रमन्यव उतो त इषवे नमः अत्र एवं स्वराः कथम् आगताः तर्हि अस्य मूलं पदानि कथं सन्ति नमः ते रुद्र मन्यवे उतो इति ते इषवे नमः पदानां स्वराः स्थिराः भवन्ति पदानां स्वराः स्थिराः भवन्ति तत्र गुरुलघु यतोहि स्वरस्य मूलं अर्थः भवति पदस्य अर्थः तदेव वदन्ति खलु आमां यथेन्द्रशत्रुस्वरतोपराधः इन्द्रशत्रुर्वर्धस्व आमां इन्द्रशत्रुर्वर्धस्व बहुव्रीहौ अन्यः स्वरः भवति तत्पुरुषे अन्यः स्वरः भवति स्वरभेदेन समासभेदो जातः समासभेदेन कार्यभेदो जातः संकल्पः अन्यः कार्यम् अन्यत् एवं भेदः कुतो जातः तर्हि स्वरापराधेन तदेव वदन्ति मंत्रो हीनः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो नतमर्थमाः स वाग्वज्रो यजमानो हिनस्ति यथेन्द्रशत्रुस्वरतोपराधात् इति प्रसिद्धं सर्वत्र श्रूयते तत्र वेदे अक्षरगणनायां तत्र गुरुलघु व्यवस्था यदा अस्ति लौकिके तथा तथा नास्ति गुरु मात्राद्वयमिति सत्यं तथा नास्ति तत्र अक्षराणि यतोहि तत्र गणनीयानि तत्र पश्यतु अत्र यत् गुरुलघु इति विषयः सः छन्दसां साधनाय नास्ति तत्र या गीतिसाधनाय पश्यतु लभेत सिकतासु तैलमपि यत्नतः पीडयन् पृथ्वी 17 अक्षराणि 17 अक्षराणि यदि लघुगुरुभेदेन अन्यथा योजयामः तर्हि अन्यच्छन्दः भवति अत्रैव पश्यतु लभेत सिकतासु तैलमपि यत्नतः पीडयन् इमानि पदानि सिकतासु लभ्यते तथा कुर्मः तर्हि अर्थः न भिद्यते किञ्च तथा गानं शक्यते वा लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्जितः कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् अत्र पदानां क्रमं यदि परिवर्तनं कुर्मः किञ्चित् अर्थभेदः समीचीनः अर्थभेदः न भवति किञ्च गीतिः न भवति तदर्थम् अत्र मात्राः भवन्ति मात्राद्वयमेव सन्ति वेदे शङ्का एवमस्ति अत्र गायत्री छन्दसि अक्षराणां गणना
गणनं साक्षात् एव साक्षादेव आपो हिष्ठामयो भुवः अष्टौ अक्षराणि तदेव नमस्ते रुद्रमन्यो नमस्ते नमस्ते रुद्रमन्यो ओ अष्टौ अत्र अक्षरद्वयमपि नास्ति न आपो न न आपो न तथा आपो तत्र मात्र हिष्ठामयो भूवः तदेव अष्टौ तावदेव साक्षात् कुत्रचित् संख्यापूरणार्थं किं तत्र पदानां विस्तारः क्रियते यथा साम्नि क्रियते सामस्वरूपं ऋग्वेदे एकत्र वदन्ति गायत्रन्तो गायति शक्वरीषु गायत्रं स्वीकृत्य शक्वरीषु गायन्ति गायत्रम् इत्युक्तौ 24 अक्षराणि शक्वरी इत्युक्तौ 56 अक्षराणि जगति अनन्तरम् अतिजगति तदनन्तरं शक्वरी अतिशक्वरी अष्टि अति अष्टि धृति अतिधृति एवम् अग्रे अतिच्छन्दांसि तो गायत्रं शक्वरीषु गायन्ति अधिकं कुर्वन्ति अत्र पश्यतु गायत्रीमन्त्रे नाम सावित्रमन्त्रे तत्सवितुर्वरेण्यम् अत्र यदि साक्षात् गणयामः 7 एव अक्षराणि भवन्ति 7 एव भवन्ति भर्गोदेवस्य धीमे 8 सन्ति धियो यो नः प्रचोदयात् 8 सन्ति किं भो इदानीं गणयति आबाल्याज्जपनस्ति परन्तु कथं साधयामः अष्टाक्षराणि तदेव तत्र अनेके विषयाः सन्ति सूक्ष्मभेदाः अत्र तु वरेणीयं नकारयकारयोः विश्लेषणम् एवमपि कर्तुं शक्यते तथा विद्यारण्यादिभिः अङ्गीकृतञ्च तत्र विद्यारण्यमहाभागाः एव गायत्री पुरस्चरणस्य विशिष्टं कल्पं रचितवन्तः तत्र 24 देवताः 24 वर्णाः एवं बहु विस्तारः अस्ति पुनः न्यासाः ध्यानम् इत्यादिकं तर्हि तत्र 24 संख्या सम्पादनीया तर्हि 24 संख्या सम्पादनार्थं वरेणीयम् अन्यच्च इयं व्यवस्था वेदे अस्ति एव यथा पश्यतु स्वः इति पदं भूः भुवः स्वः किञ्च यजुर्वेदे स्वः इति पदं कुत्रापि न भवति ते तु सुवः इति कुर्वन्ति नाम स्वः इति एकाक्षरं तत् एकाक्षरपदं यजुर्वेदिनः द्व्यक्षरं कृत्वा पठन्ति सुवः परन्तु जपे गायत्री जपे तत्सवितुर्वरेण्यं सप्ताक्षराणि तद् साधु साधु एव तत्र इतोपि वदामि पिङ्गलः एव वदति न्यूनाधिकेनैकेन निजृद्भुरिजौ द्वाभ्यां विराट् स्वराजौ इति सूत्रद्वयं 24 अक्षराणि गायत्र्या स्वरूपम् अयं सामान्यः नियमः क्वचित् 23 अक्षराणि भवन्ति क्वचित् 25 अक्षराणि भवन्ति क्वचित् 22 अक्षराणि भवन्ति कुत्रचित् 26 संख्याकानि अपि अक्षराणि भवन्ति तेन गायत्रीत्वं न नश्यते 22 संख्याकानि अक्षराणि भवन्ति चेदपि गायत्री एव तर्हि सा तदेव कथितं न्यूनाधिकेनैकेन एकं न्यूनं वा अधिकं चेत् एकेन न्यूनेन निचृत् गायत्री एकेन अधिकेन भुरिक् गायत्री भुरिक् गायत्री भुरिक् द्वाभ्यां विराट् स्वराजौ अक्षरद्वयं यदि न्यूनं गायते तर्हि विराट् गायत्री अक्षरद्वयम् अधिकं भवति तर्हि स्वराट् गायत्री नाम भुरिक् गायत्री विराट् गायत्री भुरिक् गायत्री गायत्री निचृत् गायत्री स्वराट् गायत्री एवम् एषः अपि सामान्यः विचारः इतोपि सूक्ष्मांशाः सन्ति
अर्घ्यसमये 24 गायत्री जपसमये 23 गायत्री इति पूर्वे शृणुमः। सूक्ष्मविचारः बहु भवति तत्र किं पिण्डे पिण्डे मतिर्भिन्ना प्रसङ्गानुरोधेन सः अन्यः विषयः स्यात्। अस्तु यदृच्छया वयं छन्दशास्त्रे प्रविष्टः नाम सर्वे रुचिं दर्शितवन्तः इति अहं उक्तवान्। वेदाङ्गे स्वराः इति न भवान् उक्तवान् एव तत्र वेदे न भवति इति पदमनुसृत्य एव आगच्छति। स्वराणाम् आधारः पदम्। स्वराणाम् आधारः पदम्। उदाहरणं वदामि। अग्निम् इति पदमस्ति। अग्निम् इळे अग्निम् इत्यत्र इदम् अन्तोदात्तं पदम्। अग्निम् अन्तोदात्तं तत्र अग्निं पदं त्रिभिः धातुभिः उत्पन्नम्। अक्नोति अकधातुः गमगच्छ धातुः ततश्च नी धातुः नीयते। तर्हि त्रिविधं कार्यम् अग्निपदवाच्यं भवति। अग्निः त्रिविधं कार्यं करोति। तत्र प्रधानं कार्यं किम्? अक्नोति इति प्रधानं नास्ति, गच्छति गमयति इति अपि प्रधानं नास्ति, नीयते इति प्रधानं। नीयते नाम प्रापयति। प्रापयति एव प्रधानम्। विष्णवे स्वाहा इति उक्त्वा वयम् अग्नौ आहुतिं जुहुमः। विष्णुपर्यन्तं तर्हि प्रधानं कार्यं किम्? प्रापणं। तत् नी इति धातुना जातं। नी इति तत्र अन्तिमः वर्णः, मुख्यः वर्णः, न मुख्यस्वरः। अतः सः मुख्यस्वरः इति कारणेन सः उदात्तः। त्रिषु स्वरेषु उदात्तः प्रधानः, अनुदात्तः गौणः। द्वयोः समाहारेण स्वरितः, समाहारस्वरितः। यथा पश्यतु, अत्रैव नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि एवं वदामः। अत्र नमो रुद्रेभ्यो ये पृथिव्यां पृ इत्यत्र स्वरितः दृश्यते, श्रूयते, पठामः। सः वास्तविकः वा? तर्हि न। तत्र पदानि कथं सन्ति? पदस्वरः कथमस्ति? नमः रुद्रेभ्यः ये पृथिव्यां ये अन्तरिक्षे ये दिवि। सत्यं खलु? तर्हि पूर्वम् उदात्तः अस्ति ये नमः रुद्रेभ्यः ये पृथिव्यां ये इति उदात्तः। तदनन्तरं पृथिव्याम् इत्यत्र पृ इत्यत्र अनुदात्तः। तर्हि उदात्तस्य अनुदात्तस्य संयोगेन स्वरितः जातः। नमो रुद्रेभ्यो ये पृथिव्यां, सः समाहारः, उदात्तस्य अनुदात्तस्य समाहारः। उदात्तात् परं यः अनुदात्तः सः स्वरितो भवति। सर्वत्र यजुर्वेदे उक्तं खलु उदाहरणं। नमो रुद्रेभ्यो ये पृथिव्याम्। अस्तु, नमस्ते रुद्रमन्यवे इति ऋगेव।
यद्यपि यजुर्वेदे पठन्ति सा किञ्च नमो रुद्रेभ्यः इति तु ऋक् नास्ति, सा तु यजुरेव। नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदी चीर्दशोर्ध्वासेभ्यो नमस्ते नो नृणेन्दुदयन् विष्णो यश्च नद्वेष्टितं वजम्बे ददामि। इयं ऋक् न, इयं यजुरेव। नमस्ते रुद्रमन्यव उतो देशवे नमः, नमस्ते अस्तु धन्वने बाहुभ्याम् उदते नमः, इयं ऋक् एवं। तस्मादेव बाहुरित्यमिति वदन्ति। यजुस्संहितायां यजुर्ब्राह्मणे पठन्ति, किञ्च तत्र ऋचामेव बाहुल्यम्। अनुदात्तेन उदात्त संयोगः स्वरितः वा उदात्त अनुदात्त संयोगः उदात्त अनुदात्त संयोगे स्वरितः उदात्तात् परः यः अनुदात्तः, उदात्तात् परः अस्तु पूर्वम् उदात्तः अनन्तरं यः अनुदात्तः, उदात्तात् परः यः अनुदात्तः सः स्वरितो भवति। पृथक् पदे अस्ति चेत् तथा हा, पदे अस्ति चेत् नाम पदस्वरम् आश्रित्य संहितास्वराः भवन्ति, तदर्थमेव पदप्रकृतिसंहिता इति। परन्तु उच्चारणस्थानं पश्यामः चेत् आदौ अनुदात्तः तदनन्तरम् उदात्तः तदेव स्वरितः इति परिणम्यते इति मया अवगतं पूर्वम्। अस्मिन् विषये इदमित्थतया स्पष्टता एतावता नास्ति। अस्मिन् विषये अन्ततो गत्वा पाणिनिः अपि मौनं वहति, पतञ्जलिरपि मौनं वहति। कर्मकाण्डविषये वदामि, कर्मकाण्डविषये केवलं पतञ्जलिः पाणिनिः एव न, जैमिनिः अपि मौनं वहति बहुत्र। स्वराणां विषये न कर्मकाण्डविषये, कर्मकाण्डविषये केषुचन प्रसङ्गेषु जैमिनिः अपि मौनं वहति। किमपि समाधानं वक्तुं न प्रभवति। अन्ते किं याज्ञिकीसमाख्यानादिति बहुधा, यथा बहुलं छन्दसि इति पाणिनिः वदति, तथा याज्ञिकीसमाख्यानं। तत्र अग्रे अन्यद् भवतु, सामान्यतया मन्त्रस्वरूपनिर्धारणे अपि याज्ञिकीसमाख्यानं। याज्ञिकाः ये यज्ञानुष्ठानं कुर्वन्ति श्रौतिनः, ते यावदक्षरसमुदायं मन्त्रत्वेन पठन्ति सः एव मन्त्रः इति निर्णयः अन्ततो गत्वा जैमिनिः अपि अङ्गीकुर्वन्ति, भाष्यकाराः अपि अङ्गीकुर्वन्ति, विद्यारण्यादयः। याज्ञिकानां मन्त्रविभागः अन्यः भवति, भाष्यकाराणां मन्त्रविभागः अन्यः भवति। एषा समस्या यजुर्वेदे एव। ऋग्वेदे सामवेदे इयं समस्या न भवति। तत्र तु एकः ऋक् एकः मन्त्रः स्पष्टं भवति, सर्वं सुस्पष्टं भवति। किञ्च यजुर्वेदे सन्देहः भवति, तत्रापि याज्ञिकीसमाख्यानम्। आपस्तम्भस्य अपेक्षया मन्त्रस्वरूपं पृथक् भवति। बौधायनः अन्यथा वदति, जैमिनिः अन्यथा वदति, भाष्यकारः अन्यथा वदति। एवं क्वचित् सर्वत्र न। आरम्भे एव पश्यतु, इषेत्वा ऊर्जेत्वा मन्त्रद्वयम् इति एकः अभिप्रायः, इषेत्वोर्जेत्वा एकः मन्त्रः इति एकः अभिप्रायः। इषेत्वा अनेन एकं कार्यम्, ऊर्जेत्वा अनेन अन्यत् कार्यम्, एवं कार्यद्वयमस्ति इति मन्त्रद्वयमिति केचन अभिप्रेति। एकेनैव मन्त्रेण कार्यद्वयम् इति केचन वदन्ति। एवं तत्र महान् विचारः वर्तते यजुर्वेदे। इषेत्वा शाखां शनति, ऊर्जित्वा गृह्णाति। एवं शाखाहरणमन्त्रः
तत्रैव विचारः भवति। अस्तु, स्वराणाम् आधारः पदप्रकृतिः, तदेव निरुक्तकारः वदति पदप्रकृतिसंहिता। पदानां स्वराः नियताः भवन्ति। अग्निमिति पदं चतुर्षु वेदेषु यत्र कुत्रापि भवति चेत् अन्तोदात्तमेव, सोमः आभ्युदात्तमेव। पदानां स्वरविधानं नवधा भवति इति पाणिनिः वदति। ततोपि अधिकम् अस्ति इति अन्ये वदन्ति। अस्तु, विषयान्तरं वदतु। अत्र वेदे बहुत्र स्वररहिताः इतानि वेदवाक्यानि सन्ति। सत्यं सत्यं सत्यं। तत्र तु छन्दोबद्धाः वर्तते। प्रायः यत्र स्वरपाठः न भवति तत्र छन्दांसि अपि न भवन्ति। यत्र स्वराः तत्रैव छन्दांसि इति सामान्यतया। गद्ये तत्र गद्यमित्युक्तौ तत्र स्वराः न भवन्ति। यथा इदानीम् अत्र वयं पठन्तः स्मः, अत्र स्वराः न सन्ति। उपनिषत्सु यथा बृहदारण्यकोपनिषदि, छान्दोग्ये, ऐतरेये स्वराः न, कठोपनिषदि स्वराः न सन्ति। पूर्वे सन्ति वा? केवलम् ईशावास्य तैत्तिरीय अपि? ईशावास्यं संहितायाम् अन्तर्गतम् इति कारणेन तत्र अस्ति। तैत्तिरीय उपनिषदि सन्ति। तैत्तिरीय तत्र एवम् अस्ति भोः, मन्त्राणां स्वराः ब्राह्मणं स्वररहितम्, अयं सामान्यः नियमः। केवलं सहस्राधिकाः वेदशाखाः सन्ति, केवलं तैत्तिरीयशाखायाम् अपवादः। वैतरणीशाखा अपि स्वरं नास्ति। केवलं तैत्तिरीयशाखायाम् अपवादः यत् ब्राह्मणस्यापि स्वराः वदन्ति, पठन्ति। कुत्रापि नास्ति। कर्मकाण्डेपि ब्राह्मणे नास्ति, स्वरं नास्ति। मन्त्रे कर्मकाण्डे ब्राह्मणं नैव आगच्छति खलु। उपनिषदि उपासना कर्म मन्त्रेण कर्तव्यं। मन्त्रेण ब्राह्मणं नाम विधिवाक्यं। पुष्पाणि आनय, पुष्पाणि समर्पय, अयं मन्त्रः भवति वा? न। तर्हि इदं किं भवति? ब्राह्मणवाक्यं, विधिवाक्यं। पुष्पाणि आनय, पुष्पाणि समर्पय। वनं गत्वा पुष्पाणि चित्वा आनय, देवाय समर्प्य। इदं विधिवाक्यं। मन्त्रः कः? सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकर्णाय नमः, एषः मन्त्रः। तानि आनीतानि पुष्पाणि अनेन मन्त्रेण समर्प्य। तत्रापि एवं पुष्पं धृत्वा प्रक्षाल्य अभिमुखस्थित्वा देवम् उपरि संस्थाप्य स्वयम् अधः उपविश्य शान्तेन मनसा श्रद्धया एकम् एकं पुष्पम् आत्माभिमुखं कृत्वा समर्प्य। इदं सर्वं ब्राह्मणं नाम विधिवाक्यं। मन्त्रः कः? सुमुखाय नमः, एकदन्ताय नमः, केशवाय नमः, एवं सहस्रशीर्षः पुरुषः। वैदिको वा मन्त्रः, पौराणो वा मन्त्रः, नाममन्त्रो वा बीजमन्त्रो वा, मन्त्राः अन्ये। एवं मन्त्रब्राह्मणयोः विवेकः अपि प्रायः लुप्तः लोके। ब्राह्मणमिति वेदभाष्यमेव, वेदमेव गतं कल्पसूत्राणि सन्ति, यद् वेदाङ्गे अस्ति। सत्यं। तत्र कः भेदः? अत्रापि व्यवहारः कः इति उक्तं। सत्यं। तत्रापि उक्तं। वदामि। ब्राह्मणं पठितं वा भवता? न
तथा न नाम किं परिचयः अस्ति चेत् वदामि इति। न श्रोतसूत्रं पठितं वा? अस्तु न गणति अस्तु प्रायः यदा इति इति पदस्य अनन्तरं मन्त्रम् इति इति पदस्य अनन्तरम् अवगच्छति चेत् ब्राह्मणः न तदस्तु न तन्न मम तात्पर्यं तन्नास्ति। उदाहरणं वदामि। ब्राह्मणस्य स्वरूपं ततश्च श्रोतसूत्राणां स्वरूपम् इत्यत्र कीदृशः भेदः इति वदामि। ब्राह्मणं समुद्र इव भवति, सूत्रं नदी प्रवाह इव भवति। यथा इदानीं कथितं खलु स्विष्टकृद्धोमः, दीक्षिणीयेषु स्विष्टकृद्धोमः, स्विष्टकृद्धोमः इति कर्म। तत्र कस्मिन् छन्दसि मन्त्रः पठनीयः प्रसक्तिः आगता तर्हि ब्राह्मणं तत्र प्रवृत्तं गायत्री स्विष्टकृतसंयाजी कुर्वीत। होमकरणसमये एतत् सर्वम् अनावश्यकम्। होमकरणसमये किम् आवश्यकम्? एवं हविर्ग्रहणं कृत्वा अस्मिन् स्थाने एवं प्रकारेण होमं करोतु, तावदेव। ब्राह्मणे विस्तारः भवति, ब्राह्मणे कथाः भवन्ति, ब्राह्मणे मीमांसा भवति, ब्राह्मणे ब्रह्मवादिनो वदन्ति, प्रश्नाः भवन्ति, समाधानानि भवन्ति, विकल्पाः भवन्ति। दीक्षिणीयेष्टिः एकः यज्ञः, दीक्षिणीयेष्टिविषयकं ब्राह्मणम् एकत्र न भवति। दीक्षिणीयेष्टौ अनेके क्रियाकलापाः भवन्ति। स्नानं भवति, वस्त्रधारणं भवति, अजिनधारणं भवति, होमः भवति, प्रधानहोमः भवति, स्विष्टकृतहोमः भवति, वपनं भवति, एवं बहूनि कार्याणि भवन्ति। ब्राह्मणे किं भवति? एकं प्रथमकाण्डे वदन्ति वपनं प्रथमकाण्डे अस्ति इति चिन्तयतु, वस्त्रधारणविषयः तृतीये काण्डे भवति, होमविषयः पञ्चमे काण्डे भवति। एवम् एकत्र सर्वं न भवति। तस्मात् ब्राह्मणपठनेन यज्ञस्वरूपं यज्ञानुष्ठानं कर्तुं न प्रभवामः। आपस्तम्भः किं करोति? दीक्षिणीयेष्टिः एकः यज्ञः, दीक्षिणीयेष्टौ किं किं कर्तव्यं, के के पदार्थाः, तेषां कः क्रमः, तत्र के मन्त्राः, तावदेव क्रमशः प्रत्येकस्मिन् कर्मणि क्रमशः ब्राह्मणः उद्धृत्य अत्र निर्दिशति सूत्ररूपेण। तत् श्रौतसूत्रं, सूत्रं नाम तत्। ब्राह्मणं नाम कस्मिन् छन्दसि भवतु इति ब्राह्मणे उक्तं, परन्तु कस्मिन् मन्त्रः कः इति तत्र अन्ते निर्णयः कः अस्ति ब्राह्मणे, तं निर्णयं स्वीकृत्य श्रौतसूत्रम् अग्रे गच्छति। श्रौतसूत्रं निर्णयं स्वीकृत्य अग्रे गच्छति, सर्वं न वदति। पुनः विषय यतोहि वपनं बहुषु प्रसङ्गेषु भवति। ब्राह्मणे यत्र कुत्रचित् वपनम् आगच्छति, कुत्रचित् वस्त्रधारणम् आगच्छति, अन्यत्र अन्यत्र ब्राह्मणेषु ये विषयाः सन्ति ते सर्वे क्रमेण एकत्र सङ्गृह्य यावत् ज्ञानं न भवेत् तावत्पर्यन्तं यज्ञानुष्ठानं न शक्यं। कस्मिन् अवसरे कथं तद् वेदप्रमाणेन। तत् नाम श्रौतसूत्रं, कल्पसूत्रम् एवं। तत्र आपस्तम्भः, बौधायनः, सत्याषाढः, आश्वलायनः, कात्यायनः एते प्रधानाः। शाकल्यस्य नास्ति प्रसिद्धं, श्रौतसूत्रं नास्ति प्रसिद्धं। श्रौतसूत्रम् आश्वलायनस्य साङ्ख्यायनस्य अस्ति। किञ्चित् तदनुसारेण प्रयोगाः अत्यल्पाः एव। गृह्यसूत्राणि वेदाङ्गे नास्ति। गृह्यसूत्रमिति पृथक् न, कल्पसूत्रमेव, कल्पस्यैव भागः। पूर्वभागः उत्तरभागः। यथा आरण्यकम् उपनिषत्, यथा
आरण्यकम् उपनिषद् इति यदस्ति तदपि ब्राह्मणमेव। इदानीं जनाः चत्वारः ग्रन्थाः इति वदन्ति, किञ्च मीमांसानुसारेण मन्त्रः ब्राह्मणं द्वयमेव वेदस्वरूपं। ब्राह्मणस्यैव कर्मकाण्डप्रतिपादकः भागः ब्राह्मणरूपेण, उपासनाकाण्डप्रतिपादकः भागः आरण्यकरूपेण, ज्ञानकाण्डप्रतिपादकः भागः उपनिषद्रूपेण व्यवहारे वयं वदामः। परन्तु मीमांसानुसारेण शास्त्रीयपद्धत्या तत्सर्वं ब्राह्मणमेव। मन्त्रः मन्त्रः ब्राह्मणः, मन्त्रब्राह्मणयोर्वेदनामधेयं तावदेव। एवम् अस्तु समापयामः वा अत्र? वेदाङ्गी प्रविश अत्रैव छादयन्ति हवायनं छन्दांसि एतद् यत् सर्वम् आगतं, छादयन्ति हवायनं छन्दांसि पापात् कर्मणः यस्यां कस्याञ्चित् दिशि कामयते य एवमेतत् छन्दसां छन्दस्त्वं वेद इति तस्य फलितमपि कथितम्। अयमेव विषयः मन्त्रे अपि कथम् आगतः इति अत्र निर्दिशति अग्रे। तदुक्तवृषिणा एकः मन्त्रः अस्ति ऋग्वेदस्य प्रथमे मण्डले, पुनः दशमे मण्डले स्थानद्वये आगच्छति। अपश्यं गोपामनिपद्यमानमाचपरा च पथिभिश्चरन्तं ससध्रीची सविषूचीर्वसा न आवरीवर्ति भुवनेष्वन्तः। एषः मन्त्रः सामान्यतया सूर्योपासने एषः मन्त्रः इति वदन्ति। अत्र प्राणोपासनं प्रकरणं, प्राणोपासने प्राणत्वेन अस्य मन्त्रस्य अन्वयः निर्दिष्टः। अस्य सायणभाष्यं पश्यामः। दीर्घतमा अस्य द्रष्टा अहम् अपश्यम्, वाक्यं किम्? अहम् अपश्यम्। अहम ऋषिः, अहम नाम द्रष्टा, साधकः, यजमानः। अहम अपश्यम्, अहम दृष्टवान्। यथा रुद्रे अपि अस्ति खलु, उतैनं गोपा अदृशन् अदृशन्नुदहार्यः उतैनं विश्वाभूतानि स दृष्टः। विश्वाभूतानि सः दृष्टः। भगवान् कुत्र अस्ति, भगवान् न दृश्यते, भगवान् न दृश्यते इति लोके जनाः वदन्ति। वेदस्तु बहुवारं दर्शयति। दृष्टः इति वदति, पश्य इति न, द्रक्ष्यसि इति न, दृष्टः। गोपा अदृशं भूतप्रयोगः, भविष्यप्रयोगः नास्ति। वयं तु भविष्यविषये चिन्तयन्तः स्मः वेदार्थ अज्ञानवशात्। वेदार्थज्ञानमस्ति चेत् भगवान् कुत्र अस्ति इति प्रश्नः एव न भवति। यतोहि सः दृष्टः। अत्रापि अपश्यम्, अहम् अपश्यम्। कम् अपश्यम्? गोपाम् अपश्यम्। गोपाम् अपश्यम्। गोपां नाम इन्द्रियाणां रक्षकम्। गोपदवाच्यानि इन्द्रियाणि, गोपः इत्युक्तौ इन्द्रियाणां रक्षकः। इन्द्रियाणां रक्षकः, तर्हि इन्द्रियाणां रक्षकः कः? यः एव चर्चा आसीत्, प्राणः, सः एव स्वामी, तर्हि सः एव गोपः, पशुपतिः। तम् अहम् अपश्यम्। अहम् अपश्यम्। कीदृशं तम् अपश्यम्? अनिपद्यमानम् अपश्यं गोपाम् अनिपद्यमानम्। अनिपद्यमानम्, निपद्यमानं नाम यः विनाशशीलः, निपद्यमानः विनाशशीलः, अनिपद्यमानः अविनाशशीलः नाम नित्यः, यस्य नाशः नास्ति। अनिपद्यमानं विनाशरहितम् इन्द्रियाणां रक्षकं प्राणम् अहम् अपश्यम्।
पुनः कीदृशं प्राणमपश्यं तर्हि आचपराच पथिभिश्चरन्तम् आ परा पथिभिः चरन्तम् नाम आ इत्यनेन आगच्छन्तं परा इति परागच्छन्तं नाम यः अन्तः आगच्छति यः बहिः गच्छति श्वासरूपेण अन्तः आगच्छति निश्वासरूपेण बहिर्गच्छति आच पराच पथिभिः चरन्तं तादृशं प्राणम् अहम् अपश्यम् अहं ज्ञातवान् अत्र अपश्यम् इत्यनेन ज्ञातवान् सूर्यविषये तु प्रत्यक्षं दृष्टवान् तत्र आच पराच इत्युक्तौ प्रतिनित्यम् उदयः प्रतिनित्यम् उदयति मार्गैः पथिभिः मार्गैः सत्यम् यः पश्यति सः एव यः चक्षुष्मान् भवति सः पश्यति यः चक्षुष्मान् न भवति सः न पश्यति यः द्रष्टुम् इच्छति प्रयतते यस्य च द्रष्टुं सामर्थ्यमस्ति सः द्रष्टा साधकः यजमानः सः अन्यः विषयः दृक् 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 ज्ञातवान् दृष्टवान् इत्यस्य तात्पर्यं ज्ञातवान् सः सत्यभाषी अहं दृष्टवान् तर्हि सत्यभाषणं दृश्यते वा दृश्यते केवलं शरीरमेव खलु सः उदारः तर्हि औदार्यं दृक्पदार्थो वा एषः सुन्दरः किं दृश्यते दर्शनमित्यस्य तात्पर्यं ज्ञानं ज्ञातवान् अस्तु पथिभिः नानाविधैः नाडीमार्गैः आचरन्तं पराचरन्तं च शरीरे नाड्यः सन्ति खलु शिरप्रभृतिपादपर्यन्तं सर्वासु नाडीषु एषः सञ्चरन् अन्तः आगच्छति बहिर्गच्छति तादृशं प्राणम् अहं ज्ञातवान् प्राणवायुः मुखनासिकद्वारा क्षणे क्षणे देहमध्यं समागच्छति अपि तदानीमेव पुनर्गच्छति अपि गमनागमनयोः परस्परसमुच्चयार्थौ असकृत् आवृत्तिसमुच्चयार्थौ वा चकारौ द्रष्टव्यं स च प्राणः स्वयम् अध्यात्मं वायुरूपेण वर्तमानः अपि अधिदैवम् आदित्यरूपेण अवस्थितः सन् यदा सः शरीरे भवति तदा सः प्राणरूपेण भवति अध्यात्मरूपेण यदा अधिदैवरूपेण भवति तदा सः बहिस्सञ्चारी प्राणः नाम आकाशे विद्यमानः वायुः प्राणः न आकाशे विद्यमानः वायुः बहिस्सञ्चारी वायुः तदानीं सः किं करोति सध्रीचीर्विषूचीश्च स सध्रीची स विषूचीर्वसा न आवरीवर्ति भुवनेष्वन्तः सध्रीचीः पदेन प्राची दक्षिणा पश्चिमा उदीची एताः दिशः सध्रीचीः पदवाच्याः विषूचीः पदवाच्याः आग्नेयी निरृति वायवी ईशानी एवं नाम सर्वासु दिक्षु सञ्चरन्तं वायुं वयं ज्ञातवन्तः वायुः दृष्टिगोचरः नास्ति केवलम् अनुभवगोचरः रूपरहितः स्पर्शवान् वायुः स्पर्शवान् भवति भुवनेषु अन्तः सर्वेषु लोकेषु मध्ये आवरीवर्ति पुनः पुनः आगत्य वर्तते सर्वेषु लोकेषु मध्ये नाम यावन्तः लोकाः सर्वेषु सः प्रधानः भवति पुनः पुनः सर्वत्र सञ्चरति सर्वत्र गच्छति सर्वान् पुष्णाति सर्वान् पूतं करोति पूत
शुद्धकरणसामर्थ्यं नाम पवित्रकरणसामर्थ्यं नाम मलनिवारणम् अशुचित्वनिवारणं यथा वायुः करोति तथा अन्यः कोऽपि कर्तुं न प्रभवति। वायुः सर्वत्र सञ्चरन् सर्वान् पुनाति। अग्निः पुनाति सत्यं, भूमिः पुनाति सत्यं, गुरुः पुनाति, गंगा पुनाति, किंच कं पुनाति यः तस्य समीपे गच्छति। अग्निः कं पुनाति यः अग्नौ गच्छति। अग्निः पुनाति चेत् किं भवति? नश्यति, सः ज्वलति। किंच वायुः तथा, वायुः सर्वान् पुनाति। यत्र पदार्थः भवति तत्र गत्वा तं पुनाति। तदेव तस्य श्रेष्ठत्वं, ज्येष्ठत्वमिति। अस्यैव सूर्यपरः अपि अर्थः अस्ति। एवं वेदमन्त्राणाम् अत्यन्तं सूक्ष्माः उदाराः उदात्ताः अर्थाः भवन्ति। तान् सर्वान् अर्थान् भगवदनुग्रहेणैव गुरोः शास्त्रानुग्रहेणैव ज्ञेयाः भवन्ति। अत्र तु केवलं ईषत् बिन्दुमात्र निदर्शनस्य प्रयत्नः। अस्तु, इदानीं समयः समाप्तः, सन्ध्यासमयः। अद्य गुणद्वयं वयं दृष्टवन्तः। इतोपि द्वित्राः गुणविशेषाः प्रथमे अध्याये वर्णिताः। तदनन्तरं प्रथमोऽध्यायः समाप्यते। द्वितीयाध्याये अन्यविशेषाः भवन्ति। श्वः वयं द्वितीयाध्यायं पश्यामः। प्रथमे अध्याये अवशिष्टाः ये गुणविशेषाः तान् संक्षेपेण एव श्वः दृष्ट्वा अग्रे गच्छामः। इदानीम् अद्य अत्र समापयामः। नमो नमः, धन्यवादाः। वेदार्थस्य प्रकाशेन तमोहार्दं निवारयन् पुमर्थांश्चतुरो देयात् विद्यातीर्थो महेश्वरः। शास्त्रं शारीरमीमांसा देवस्तु परमेश्वरः। आचार्याः शङ्कराचार्याः सन्तु मे जन्म जन्मनि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ तत्सत्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। धर्मस्य विजयोस्तु, अधर्मस्य नाशोस्तु, प्राणिषु सद्भावनास्तु, विश्वस्य कल्याणमस्तु। नमः पार्वतीपतये। हर हर महादेव।